खी चक्री चन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽ शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इतीदं कीर्तनी यस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् य इदं श्रुणुयान् नित्यं यश्चापि परिवीर्तयेत् नाशुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्त ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धन समृद्ध स्यात् क्षुद्र सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामान अपनी याद गामी प्रजा थीचा पूणी